Titiya Skandaha, the Dwadashodhyayaha, 12th chapter from Sloka 30. नैतत्पूर्वै कृतं त्वद्ध्ये न करिष्यन्ति चापरे यत्त्वं दुहितरं गच्छेः अनिगृह्याङ्गजं प्रभुः तेजीयसामपि ह्येतन् न सुश्लोक्यं जगद्गुरो यद्वृत्तम् अनुतिष्ठन् वै लोकक्षेमाय कल्पते तस्मै नमो भगवते य इदं स्वेन रोचिषा आत्मस्थं व्यञ्जयामास सधर्मं पातुमर्हति इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतीन् प्रजापतिपतिस्तन्वं तत्याज व्रीडितस्तदा तां दिशो जगृघुर्घोरां निहारं यद्विदुस्तमः कदाचिध्यायतः स्रष्टुः वेदा आसन् चतुर्मुखात् कथं स्रक्ष्यामहं लोकान् समवेतान् यथा पुरा
स्तोत्रं कर्मतन्त्रम् उपवेदनयै सह धर्मस्य पादाश्चत्वारः तथैवाश्रमवृत्तयः विदुर उवाच स वै विश्वसृजामीशः वेदादीन् मुखतोऽसृजत् यद्यद्येनासृजद्देवः तन्मे ब्रूहि तपोधन मैत्रेय उवाच ऋग्यजुस्सामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शास्त्रमेज्यां स्तुतिस्तोमं प्रायश्चित्तं व्यधात्क्रमात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः स्थापत्यं चासृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहास पुराणानि पंचमं वेदमीश्वरः सर्वेभ्य एव वक्त्रेभ्यः ससृजे सर्वदर्शनः षोडशयुक्तौ पूर्ववक्त्रात् पुरीष्यग्निस्तु तावत्
आप्तोर्यामातिरात्रौ च वाजपेयं स गोसवम् विद्यादानं तपस्सत्यं धर्मस्येति पदानि च आश्रमांश्च यथा संख्यम् असृजत् सह वृत्तिभिः सावित्रं प्राजापत्यं च ब्राह्मं चात बृहत् तथा वार्ता संशयशालीन शिलोञ्च इति वैगृहे वैखानसा बालकिल्या औदुम्बरा पेन पावने वैखानसा बालकिल्या औदुम्बरा फेन पावने न्यासे कुटीचकः पूर्वं बहुवोदो हंस निष्क्रियौ वीक्षिकी त्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृतयश्चासन् प्रणवो हि अस्य दह्रतः तयोष्णिगासीलोमभ्यः गायत्री च त्वचो विभोः दृष्टुं मांसात् स्नुतो नष्टुप
जगत्स्थिस्न प्रजाः पतेः मज्जायाः पंक्तिरुत्पन्ना बृहतीः प्राणतो भवत् स्पर्शः तस्या भवज्जीवः स्वरो देह उदाहृतः ऊष्माणमिन्द्रियाण्याहुः अन्तस्था बलमात्मनः स्वरा सप्तविहारेण भवन्ति स्म प्रजापतेः शब्द ब्रह्मात्मनस्तस्य व्यक्ताव्यक्तात्मनः परः ब्रह्मावभाति विततः नानाशक्त्युपबृंहितः ततोपरामुपादाय ससर्गाय मनोदधे ऋषीणा भूरि वीर्याणाम् अपि सर्गमविस्तृतम् ज्ञात्वा तद्धृदये भूयः चिन्तयामास कौरव अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यदा न ह्येदन्ते प्रजानूनम् दैवमत्र विघातकम्
एवं युक्तकृतस्तस्य दैवं चावेक्षतस्तदा तस्य रूपमभूद्वेधा यत्कायम् अभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत यस्तु तत्र पुमांसो भूत् मनुस्वायम्भुवस्वराट् स्त्रियासि क्षतरूपाख्या महिष्यस्य महात्मनः तदा मिथुनधर्मेण प्रजा हि येदां बभूविरे स चापि शतरूपायां पञ्चापत्यान्यजीजनत् प्रियव्रतोत्तानपदौ प्रियोव्रतोत्तानपादौ तिस्रः कन्याश्च भारत आकूतिर्देवहूतिश्च प्रसूतिरिति सप्तम आकूतिं रुचये प्रादात् कर्दमायतु मध्यमा दक्षायादात् प्रसूतिं च यत आपूरितं जगत्